चतुर्थस्कन्धः अथ तृतीयोऽध्यायः third chapter from sloka 16 श्रीभगवानुवाच स्वयोदितं शोभनमेव शोभने अनाहुता अप्यभियन्ति बन्धुषु ते यद्यनुत्पादितदोषदृष्टयो अलीयसानप्यमदेन मन्युना विद्यातपो वित्तव पुन्मयः कुलैः सतां गुणेशद्विरसत्तनेतरैः संहताय मृतमानदुर्दृशः स्तब्धा न पश्यन्ति हि धाम भूयसा एतादृशानां स्वजनव्यपेक्षया गृहान् प्रतीयारणमस्थितात्मनाम् गतान् वक्रधियाभिचक्षते आरोपितभ्रूभिरमर्शनाक्षिभिः तारिभिर्नव्यतते शिलीमुखैः तेर्दिताङ्गो हृदयेन दूयता स्वानाव्यता वक्रधियां दुरुक्तिभिः विवानिशं दप्यति मर्मताडितः
उत्कृष्टगते प्रजापते प्रियात्मजानामसि सुभृतं वता अथापि मानं न पितुः प्रपत्स्यते मदाश्रयात् परितप्यते यतः पापच्यमानेन हृदा तुरेन्द्रियः समृद्धिभिः पूरुषबुद्धिसाक्षिणाम् अकल्पयेषाम् अधिरोढुमञ्जसा पदं परं जेष्ति यथा सुरा हरिम् प्रश्रयणाभिवादनम् विधीयते साधुनितस्तु मध्यमे राजे स्वरस्मै पुरुषाय चेतसा भाषयायैव न देहमानिने तत्त्वं विशुद्धं वसुदेव शब्दितम् यदीयते तत्र कुबानकावृतः तत्त्वे च तस्मिन् भगवान् वासुदेवः अधोक्षजो मे नमसा विधीयते तत्ते निरीक्ष्यो न पितापि देहकृते दक्षो ममत्वित्तदनुव्रताश्च ये यो विश्वसिद्
विश्वसिद्ध्यज्ञगतं वरोरुमाम् वरोरुमाम् यो विश्वसिद्ध्यज्ञगतं वरोरुमाम् अनागतं दुर्वचसा करोतिरः व्रजस्यसि अतिहाय मद्वचो भद्रं भवत्या न ततो भविष्यति संभावितस्य स्वजनात् पराभवो यदा स सद्यो मरणाय कल्पते